ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिभिः ध्रुवन्तैश्चरास्तिश्चराश्चन्तारयितान् ध्रुवम् अयं मुहूर्तसुमुहूर्तवस्तु लक्ष्मी वेङ्कटेश्वर स्वामी अनुग्रह सिद्धिरस्तु येन बद्धबले राजा दानवेन्द्र महाबलाः निरक्षेण चिरवन्दनो रक्षः मध्यविश्वं पञ्चदशेन मध्यविदं वातेन सगरेण रक्षः येन बद्धबले राजा दानवेन्द्र महाबला निरक्षेण चिरवन्दनो ओं बृहक्षः मध्यपश्यं पञ्चदशेन मध्यविदं वातेन सगरेण रक्षाः लक्ष्मी वेङ्कटेश्वर स्थामहिवता इत्यर्थ्यानभनोदिभगवान् सर्वात्मकाः अक्षतलङ्कारं कृत्वा अक्षतलङ्कारं समर्पयामि रोक्षाः बर्हिद्या साध्या नेत्राचम्याः ओं केशव नारायण माधव गोविंद गोविंद गोविंदाय नमः विष्णवे मधुसूदन त्रिविक्रम वामन श्रीराम